ब्राह्मणेभ्यो नमः। करिषमगणपते नमः। दुर्गा नमः। संसरस्वत्यै नमः। अक्षं क्षेत्रपालाय नमः। ओं परमात्मने नमः। ब्रह्म प्रजापति गायत्री छन्दः परमात्मा देवता प्राणायामे योगः। ओं सत्यं तत्सप्तपरेण्यमृतोदिं श्रीमहे जीवनां समः अञ्जनान्तवः नारायणाय साध्यानारायण देवी गायत्री छन्दः परमात्मा देवता वामदेवदेवती छन्दः सदाशिवरुद्रो देवता। ओं नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमो नारायणाय शुभाभ्यां शुभपुण्यतिथौ स्वस्ति कृष्णाद्य भगवतो वासुदेव महापुरुषस्य शुभे शोभने मुहूर्ते विष्णुराज्यं प्रवर्तमानस्याद्य ब्रह्मणो द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे अष्टांशतमे कलियुगे प्रथमपादे जम्बुद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणभारते दण्डकारण्ये गोदावर्याः दक्षिणे कुले शालिवाहनटके बौद्धावतारे परशुरामक्षेत्रे पञ्चाशत्कोट्यानकक्षेत्रे पश्चिमसमुद्रतीरे गोकर्णमण्डले गोराक्षदेशे पादवासयुक्तायां शुभायां शुभनक्षत्रा शिवयोगा शुभकरणादिविशेषविशिष्टायां शुभायां शुभपुण्यतिथौ यजमानस्य गृहसः कुटुम्बानां क्षेमः स्थैर्यविद्याभयानन्दायुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकापुरुषार्थसिद्ध्यर्थं अश्विनक्षत्रे मेषराशो जातस्य अनिल दास नामधेयस्य ग्रहाः अरिष्टस्थाने सुचिराभिषाङ्ग्रहणं शुभ एकादशस्थानबलावाप्त्यर्थं कान्तायाः कृत्तिकानक्षत्रे वृषभराशो जातायाः आशलतानां न्यायग्रहाः अरिष्टस्थाने सुचिराभिषाङ्ग्रहणं शुभ एकादशस्थानबलावाप्त्यर्थं देवदम्पत्योः कुमारकस्य नक्षत्रे सिंहराशो जातस्य विनीश नामधेयस्य ग्रहाः अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं शुभैकादशस्थानबलावाप्त्यर्थं तद्भगिन्याः अश्लेषा नक्षत्र कर्कटकराशो जातायाः विनीहानां न्यायग्रहाः अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं शुभैकादशस्थानबलावाप्त्यर्थं तदनुजस्य पूर्वाषाढनक्षत्रे कुम्भराशो जातस्य विपुल नामधेयस्य ग्रहाः अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं शुभैकादशस्थानबलावाप्त्यर्थं यजमानस्य पितुः जन्मनक्षत्रे जन्मराशो जातस्य महाबल अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं शुभैकादशस्थानबलावाप्त्यर्थं यजमानस्य मातुः जन्मनक्षत्रे जन्मराशो जातायाः आनन्दीनां न्यायग्रहाः अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं शुभैकादशस्थानबलावाप्त्यर्थं यजमानस्य अनुजस्य शतभिषा नक्षत्र कुम्भराशो जातस्य सुनील नामधेयस्य ग्रहाः अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं जन्मराशो जातायाः सन्ध्यानां न्यायग्रहाः अरिष्टस्थाने सुस्थिराभिषाङ्ग्रहणं सिद्धिद्वारा इहामुत्र सकलभोगारचन्द्रविधपदपुरुषार्थसिद्ध्यर्थं लक्ष्मी सत्यनारायण स्वामिनः पूर्णानुग्रह प्राप्त्यर्थं सत्यनारायण स्वामी प्रीत्यर्थम् आङ्गीकृत सत्यनारायण व्रताङ्गत्वेन सम्पादित सामग्र्या गौरी गणपति वर्णलोकपालक आदित्याजनमग्रह उद्दिश्य यथाशक्ति यथा मिलितोपचारद्रव्यैः कल्पोक्तप्रकारेण ध्यान आवाहनादि षोडशोपचार पूजाख्यं कर्म कर्तुं तदानूदविकृताहित्यर्थं गुरुगणपति पूजन कलशप्रतिष्ठापन देवता प्रतिष्ठापन सत्यनारायण पूजन पूर्वक तत्र कथा श्रवणं च आचार्य कारयिष्ये कर्त्रा प्रेरितोऽहं करिष्ये कुरुष्व। तानो आमन्त्रे समर्जन्तः आनाधेनर्वागस्मानुपसृष्टदैतो तदेव लग्नं सुजनं दुरेव काराहं चन्द्रबलं देव विद्याबलं दैवबलं देव लक्ष्मीपतें ते स्मरामि। सुमुहूर्तमस्तु सुप्रतिष्ठमस्तु द्रव्यमस्तु सर्विघ्नेन प्रथमाप्त्यर्थमारूपगणेश पूजां करिष्ये। गुरवे नमः। गुरुब्रह्मा गुरुविष्णु गुरुसाक्षात् महेश्वरः गुरुरेव जगत्संस्मे श्री गुरवे नमः। श्री गुरुभ्यो नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्ते नमः। गुरुभ्यो नमः। प्रार्थनां समर्पयामि। अनज्ञान्दिः गणपतिदेवेन्द्रन सोल्ले सुमुखश्चेकदन्तश्च कपिलोकजगरणकः लम्बोदरस्य दुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशीकान्नामानि यः विद्यारम्भे विवाहेषु प्रवेशे दुर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य जायते। शुक्लाम्बरधरं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा अविघ्नं कुरु मे देव सर्वकार्ये सर्वदा। महागणपते नमः। प्रार्थनां समर्पयामि। गणानां त्वा समतो गणपतिर्जगति मण्डलमध्ये गणपत्यावाहने विनियोगः। गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पर आनशृणुनोदविसिद्धं ये महागणपतिमन्नागच्छागच्छमण्डलमध्ये आवाहयामि। आवाहितोपवासं प्रसीद प्रसीद। समर्पयामि। आसनं समर्पयामि। स्वागतं समर्पयामि। पादयोः पाद्यं पाद्यं समर्पयामि। जरगमर्कं समर्पयामि। गायत्रं समर्पयामि। स्नानं मा भविष्यामि भुवः स्थानमुर्जेतनातुनामहिरणाचक्षसयोषोदमुरसस्तस्य वाजनेनाः उषधिरमात्राः तस्मारङ्गामि शिक्षानुलाभो जनराजन महागणपते नमः। स्नानं समर्पयामि। स्नानानन्तरे वस्त्रं समर्पयामि। उपवीतं समर्पयामि। आभरणानि समर्पयामि। गन्धद्वारां दुरादर्शां। पञ्चपृष्ठाकरेषुणीश्वरीं सर्वभूतानां तामियोपह्वयेष्वरीं गन्धं समर्पयामि। अर्चतः प्रार्चतः प्रियमेधा रुद्रकावदुप्रदुष्पचलक्षतां समर्पयामि। आयने परायणे दुर्मार्गपुष्पणीः दृष्टतः एव पुष्पाणि समर्पयामि। नामपूजां करिष्ये। सुमुखाय नमः, मेघदन्ताय नमः, कपिलाय नमः, गजगणकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, दुर्गेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, कुमारगुरवे नमः, सर्वसिद्धिप्रदायकाय नमः, श्रीमहागणपते नमः। द्वादशनामपूजां समर्पयामि। धूपमाग्रापयामि, दीपं दर्शयामि। नैवेद्यार्थदेवस्वस्वादुरप्रसवेष्णोपाभ्यां सूक्ष्महस्ताभ्याम् ॐ भूर्भुवः स्वः सत्यन्तर्तेन परिषिच्यामि। ॐ भूर्भुवः महागणपतिहस्तप्रक्षालनं समर्पयामि। मुखशुद्धिं समर्पयामि। ताम्बूलं समर्पयामि। विश्वतः चक्षुर् विश्वतो मुखो विश्वतो बाहुर् विश्वतस्पादानि नाशमायान्तु सर्वाणि सुरनायक। अनया पूजया सकलविघ्नहर्ता श्रीमहागणपतिः प्रीयतां। गणपतिमण्डलपाठे निर्विघ्नं कुरु, निर्विघ्नं कुरु, निर्विघ्नं कुरु। अतः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। हरिपद्मले कलशदेवताभ्यो नमः। कलशपाठे लक्ष्मीनारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः। कलशपाठानि वाणीहिरण्यगर्भाभ्यां नमः, श्रीपुरन्दराभ्यां नमः, अरुन्धती वसिष्ठाभ्यां नमः, सीतारामाभ्यो नमः, मातृभ्यो नमः, पितृभ्यो नमः, आचार्येभ्यो देवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामादिदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। आवाहित कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि। अथ आदित्यादि नवग्रह पूजनं च करिष्ये। हरिमन्त्रोल्ले आकृष्णेन इत्यस्य हिरण्यस्तुतदेवतास्तादित्यग्रहमावाहने विनियोगः। ओमाकृष्णेन रजसा वर्तमानो निवेशेन मृतमर्त्यञ्च हिरण्येन सविता देवो या आदिपूर्णानि पश्यन्। हरिप्रदेवतासु सकलवाड्ले भू आदित्यग्रहमावाहि, आदित्यग्रहमावान्, स्वादित्यग्रहमावान्, गुरुः स्वादित्यग्रहमावाहयामि। आदित्यादिमः स्थापयामि, पूजयामि। परिवर्तने आदित्यादि परमग्रह आवाहनं। ओम आप्यास गौतम सोमो गायत्री हरिप्रदेवता चन्द्रग्रहमावाहने विनियोगः। ओम आप्याय सुसमे एतदेषतस्वावृष्ट्यं भवावादिसङ्गते। हरिप्रदेवता भूचन्द्रग्रहमावाहि, भूचन्द्रग्रहमावाहि, चन्द्रग्रहमावाहयामि। भूर्भुवस्व चन्द्रग्रहमावाहयामि। चन्द्रानः स्थापयामि, पूजयामि। अग्निर्मोर्धविरवङ्गारको गायत्री हरिप्रदेवता अङ्गारकग्रहमावाहने विनियोगः। ओम अग्निर्मोर्धादिवक्कपतिः पृथिव्या अयम् अपामृतां सृजन्ते। हरिप्रदेवता अङ्गारकग्रहं दर्शमत्यावाहयामि। भुवङ्गारकग्रहमावाहयामि, भुवङ्गारकग्रहमावाहयामि, भुवङ्गारकग्रहमावाहयामि। भूर्भुवस्व अङ्गारकग्रहमावाहयामि। अङ्गारग्रहाय नमः स्थापयामि, पूजयामि। बुद्बुद्ध्यध्वं बुधवस्तुष्टपरिप्रदेवता बुधग्रहमावाहने विनियोगः। ओम बुद्बुद्ध्यध्वं समनसस्सकाय समग्रविन्दं भवस्वनीलाः तरिक्रामग्निवशसञ्च देवेन्द्रावतोऽसरिह्वेवः। हरिप्रदेवता सहित बुधग्रहं दर्शमत्यावाहयामि। भूबुधग्रहमावाहयामि, भूबुधग्रहमावाहयामि, भूबुधग्रहमावाहयामि। भूर्भुवस्वः बुधग्रहम् आवाहयामि, स्थापयामि, पूजयामि। हरिमन्त्रोले बृहस्पति समदो बृहस्पतिस्तुष्टव हरिप्रदेवता बृहस्पतिग्रहमावाहने विनियोगः। ओम बृहस्पति आदिर्वरः आदिमध्यमादिपतिमध्येषु यद्दीदयजमसर्वतः प्रजातृणं हरिप्रदेवता बृहस्पतिग्रहं दृढमस्यावाहयामि। भू बृहस्पतिग्रहमावाहयामि, भू बृहस्पतिग्रहमावाहयामि, स्व बृहस्पतिग्रहमावाहयामि। भूर्भुवस्व बृहस्पतिग्रहमावाहयामि, स्थापयामि, पूजयामि। हीनं भक्तिहीनं जनार्दन यदपूजितं मया देवा परिपूर्णं तदस्तुते। अमोघं पुण्डरीकाक्षं नरसिंहं दैत्यसूदनं ऋषिकेशं जगन्नाथं वागीशं वरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनातीतं जानकी वल्लभं हरिं प्रणमामि सदा भक्त्या। नारायणमतः परं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते विस्तारेषु सर्वेषु तथानिष्टवयेषु च नामान्येतान् सङ्कीर्त्य ईप्सितं फलमाप्नुयात्। सत्यनारायणं देवं वन्देऽहं कामदं प्रभं लीलया विदितं विश्वं येन तस्मै नमो नमः। विष्णुं जिष्णुं महाविष्णुं ब्रह्मविष्णुं महेश्वरम् अनेकरूपं दैत्यान्तं नमामि पुरुषोत्तमं। लक्ष्मी सद्य सत्यनारायण ಸ್ವಾಮಿ ನಿರ್ಮಾ ಪ್ರಾರ್ಥಯಾಮಿ. ಮಾಂತರಲಿಕ್ಕೊಂದು ಪ್ರಾರ್ಥನೆ ಮಂತ್ರ ವಿಶೇಷವಾದ ಕರ್ಮದ ಅವಸಾನ ಕಾಲ, ದೇವರನ್ನ ಪ್ರಸನ್ನ ಕಾಲ ಅಂದು ಈ ಕಾಲ ನಿರ್ತದೆ. ಸುರುಕಾದ ಕಾಡು ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಂಡು ಕರ್ಮಾಧೋ ಕರ್ಮ ಮಧ್ಯೆ ಕರ್ಮಾಂತೇಜ ಪುನಃ ಪುನಃ ಪಡೆದು ಒಂಜಿ ಸತ್ಕರ್ಮಾದಿಗಳನ್ನ ಮಾಡ್ಕೊಡುಂದಂಟ ಸುರು ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಂಡು ಮಧ್ಯಭಾಗಲ್ಲ ಅಂಚನೆ ದೇವರನ್ನ ಪ್ರಸನ್ನ ಕಾಲ, ಕರ್ಮಾಂತರ ಅವಸಾನ ಕಾಲಕ್ಕೆ ಪದೇ ಪದೇ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಂಡು ಕೊಡೋದು. ಪ್ರಾರ್ಥನೆ ಮಂಟದಾರ ಮನಸ್ಸು ಅಂತ ಕಾಮನೆಗಳು ಇಷ್ಟಾರ್ಥ ಉಂಟು. ಇದು ಮಾತ್ರ ದೇವರ ಕೇಳನೆ ಪ್ರಾರ್ಥನೆ ಅಂತ ಪಡ್ತೇವೆ. ಆ ಪ್ರಾರ್ಥನೆ ಪ್ರಾರ್ಥನೆ ಕರಣಂ ವರಂ ವರರೂಪಟ ಭಗವಂತ ಅನುಗ್ರಹ ಮಾಡ್ತು ಪಡೆದ ವಿಚಾರ. ಜಾಸ್ತಿ ದಿನ ನಿಖಲಿನ ಉದ್ದೇಶ ಮಾಂತರಗಳ ಬರ್ಪಂಚ ರೈತರ ತೊಂದರೆಗಳು ಕಷ್ಟಗಳಿದ್ದಿಂದ ಇದು ಮಾಂತ ಪರಿಹಾರ ಕೊಡಾಟ್ಲ, ಮಾಂತರ ಶ್ರೇಯಸ್ಸು ಇಷ್ಟಾರ್ಥ ಪ್ರಾಪ್ತಿ ಕೊಡಾಟ್ಲ ಕಾಣಿದ ವಸ್ತು ಗಣಪತಿ ದೇವರನ್ನ ಆರಾಧನೆ. ಗಣಪತಿ ಹೋಮ ಮುಖಾಂತರ ಮಾಡ್ಕೊಂಡು ಮಧ್ಯಾಹ್ನದ ಹೊತ್ತು ಲಕ್ಷ್ಮೀ ನಿವಾರಣ ಪೂರ್ವಕವಾದ ಲಕ್ಷ್ಮೀ ಪ್ರಾಪ್ತಿ ಕೊಡೋದು ಸತ್ಯನಾರಾಯಣ ದೇವರನ್ನ ಆರಾಧನೆ. ಓಳು ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ಒಳ್ಳೆಯರು ಆಡೆಗೆ ಲಕ್ಷ್ಮೀ ಪ್ರಪಂಚದ ಸಹಜ ಅಂತಾನೆ. ಲಕ್ಷ್ಮೀ ಸತ್ಯನಾರಾಯಣ ದೇವರನ್ನ ಕಲಶ ಮಧ್ಯೆ ಆವಾಹನೆ ಮಾಡ್ಕೊಂಡು ಕಲ್ಪೋಕ್ತ ಪ್ರಕಾರವಾದ ಧ್ಯಾನಾವಾಹನಾದಿ ಷೋಡಶೋಪಚಾರ ಪೂಜೆ ಮಾಡ್ಕೊಂಡು ಪೂಜೆ ಅಂಗವಾದ ಸಪಾದಾವಣ ಪಂಚನ ನೈವೇದ್ಯನ ಭಗವಂತಗೆ ಸಮರ್ಪಣೆ ಮಾಡ್ಕೊಂಡು ಮಂಗಳಾರತಿಗಳನ್ನು ಮಾಡ್ಕೊಂಡು ಪಂಚನ ಪೂಜೆ ಅರ್ಘ್ಯಪಾದ್ಯಾದಿಗಳನ್ನು ಅಂತ ಭಗವಂತ ಸ್ವೀಕಾರ ಮಾಡ್ತದ್ದು. ಇಲ್ಲಿಗಾವಡು ನಿಖಲಗಾವಡು. ಬಂಧು ಮಿತ್ರರಿಗಾವಡು, ಕುಟುಂಬಸ್ಥರಿಗಾವಡು, ಪಪ್ಪ ಅಮ್ಮಗಾವಡು, ಬರ್ಪಣಂಚಿನ ವೇತದ ಮಿಕ್ಕೆಗಳು ದಂಪತಿಗಳಿಗೆ ಜೋಕ್ಲೆಗೆ ಮಾಂತರೆಗಳ ಬರ್ಪಣಂಚಿನ ವೇತದ ತೊಂದರೆಗಳು, ಕಷ್ಟಕಾರ್ಪಣ್ಯಗಳು, ದುರಿತ ದೋಷಗಳಿತ್ತು ಮಾಂತ ದೂರೀಕರಿಸಾವಡು. ಮಾಂತರೆಗಳು ಬರ್ಪಣಂಚಿನ ವಾತ ಪಿತ್ತ ಕಪೋದ್ಭವಾದಿ ನಾನಾರೋಗ, ರಾಜಭಯ, ಚೋರಭಯ, ಜಲಭಯ, ಅಗ್ನಿಭಯ, ಪಣಪಂಚನ ಮಹಾಭಯ, ವಾತ ಪಿತ್ತ ಕಪೋದ್ಭವಾದಿ ನಾನಾರೋಗ, ಮೃತ್ಯುಕಂಠ ದೋಷವನ್ನು ಮಾತ್ರ ನಿರ್ಭಯಗೊಳಿಸ ಪ್ರತಿಯೊರಿಗಲ ಆರೋಗ್ಯ ದೀರ್ಘಾಶ ಅನುಗ್ರಹ ಮಾಡ್ತಿದ್ದಾರೆ. ನೀರಾವಡು, ಇಲ್ಲಾಲ್ ತಾಕರಾವಡು, ಬಂಧು ಮಿತ್ರರಾವಡು, ನಿಕ್ಲಿಕ್ಲ ಮಾಂತಂಚಿನ ನಿಕ್ಲಿನ ಕರ್ತವ್ಯ, ವ್ಯವಹಾರ, ಉದ್ಯೋಗ, ಕೃಷಿ ಕಾರ್ಯಟ್ಟು ದಿನೇ ದಿನೇ ಅಭಿವೃದ್ಧಿ, ಪ್ರಗತಿನ ಅನುಗ್ರಹ ಮಾಡ್ತಿದ್ದಾರೆ. ಐಕ್ಯ ಬರ್ಪಣೆ ತರದ ತೊಂದರೆಗಳಿದ್ದಾನೆ ಮಾತ್ರ ಭಗವಂತ ದೂರೀಕರಿಸಾಡು. ಜೋಕ್ಲೆಗಳಂಚನೆ ದುಂಬಗು ವಿದ್ಯಾಕ್ಷೇತ್ರದ ಅಭಿವೃದ್ಧಿಲ, ವಿದ್ಯೆ ಕ್ಷೇತ್ರದ ಇಪ್ಪಣಂಚನೆ ಓತರದ ಪ್ರತಿಬಂಧ ದೋಷಗಳು, ಹಿನ್ನಡೆಗಳು, ಕಷ್ಟಗಳಿರ್ತದೆ, ಇದು ಮಾತ್ರ ದೂರೀಕರಿಸ ದಾಖಲೆಗಳ ಅಂಚನೆ ವಿದ್ಯಾಭಿವೃದ್ಧಿ, ದುಂಬಗು ಸದ್ಭವಿಷ್ಯಲ ಭಗವಂತ ಆಕ್ಲೆಗಳ ಅನುಗ್ರಹ ಮಾಡ್ತಿದ್ದಾರೆ. ಬಯ್ಯದ ಭಕ್ತರು ಹೊರಗಜ್ಜನ ಸೇವೆ, ನೃತ್ಯ, ಕೋಲ ಸೇವೆ ಎಲ್ಲ ಕೊರಿಯರೊಳ್ಳಾರು. ಇಲ್ಲ ಭಗವಂತ ಇದ್ದ ರೀತಿಯ ನರ್ಲಾಟ ಕೊಟ್ಟು ಆ ಕೋಲದ ಸೇವೆದ ಸತ್ಫಲಲ ಮಕ್ಕಳಿಗೆ ಸಕುಟುಂಬಕ್ಕೆ ಅನುಗ್ರಹ ಮಾಡ್ತಿದ್ದಾರೆ. ಇರ್ತಾವರ ಪರ್ಪಂಜನ ಕಷ್ಟ ದುರಿತ ಮಾತ್ರ ದೂರೀಕರಿಸ ಮಕ್ಕಳನ್ನ ಮನಸ್ಸು ಮಾತ್ರ ಇಷ್ಟಾರ್ಥ ಕಾಮನೆಗಳು ಮಾತ್ರ ಭಗವಂತ ಕಾಲಕಾಲ ಅನುಗ್ರಹ ಮಾಡ್ತಿದ್ದು ಆರೋಗ್ಯಕರವಾದಂಥ ದೀರ್ಘಾಶ ಇದು ಉದ್ದೇಶವಾದ ಅನ್ನದಾನ ಮಾಡ್ತಿರುಳ್ಳಾರು. ಅನ್ನದಾನ ಸತ್ಫಲ ಭಗವಂತ ಇಲ್ಲಗಳ ನಿಕ್ಲೆಗಳ ಅನುಗ್ರಹ ಮಾಡ್ತು, ರಕ್ಷಣೆ ಅನುಗ್ರಹ ಮಾಡ್ತು. ಹೊರಡು ಇಲ್ಲ ಇಪ್ಪಣಂಚಿನ ಏ ಥರದ ವಾಸು ದೋಷಗಳು ಇತ್ಯಾದಿ ಬಾಧಾ ದೋಷಗಳು ಏನ ದುರ್ದೋಷಗಳಿತ್ತು ಅಂತ ದೂರೀಕರಿಸ ಇಲ್ಲಗಳ ನಿಕ್ಲೆಗಳ ರಕ್ಷಣೆ ಅನುಗ್ರಹ ಮಾಡ್ತು. ಆ ಚಂದ್ರಾರ್ಕ ನಿಕ್ಲ ವಂಶ ಬಾಳಿ ಬೆಳಗ್ಗೆ ಅಂತ ಯೋಗವಾಗಿರ ಅನುಗ್ರಹ ಮಾಡ್ತು. ನಿಮಾಂತ ಗಣಪತಿ ಹೋಮ, ಸತ್ಯನಾರಾಯಣ ಪೂಜೆ, ಬೈಗಾಪಣಂಚನ ಹೊರಗಜನ ಸೇವೆದ ಸಂಪೂರ್ಣ ಫಲ, ಅನ್ನದಾನದ ಸಂಪೂರ್ಣ ಫಲ ನಿಖಿಲ ಪಾಲಕ ಅನುಗ್ರಹ ಮಾಡ್ತದೆ. ಉತ್ತರೋತ್ತರವಾಗಿ ಶ್ರೇಯಸ್ಸು ಅನುಗ್ರಹ ಮಾಡ್ತಂಚಿನ ಬಹುವಾರ ಆರಾಧನೆ ಮಾಡ್ತಂಚಿನ ಲಕ್ಷ್ಮೀ ಸಹಿತನಾಂಚನ ಸತ್ಯನಾರಾಯಣ ದೇವರುಗಳ, ವಿದ್ಯಾರಾಧನೆ ಮಾಡ್ತಂಚಿನ ಮನೆ ದೇವರಿಗೆ, ದುರ್ಗಾ ಪರಮೇಶ್ವರ ದೇವ ದೇವರು, ಗುರು ಹಿರಿಯರು, ಕುಲದೇವರು, ಆಗಣೆ ಸಬರಿವಾರ ಸೋಮನಾಥ ದೇವರ ವಿಶೇಷವಾದ ಕೊರಗಜ್ಜಗಳ ಸೇರಣೆ, ಕುಲದೇವರನ್ನ ಸೇರಣೆ ಮಾಡುತ್ತೆ. ಆ ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪ್ರಾರ್ಥನೆ. ಓಂ ಶಾಂತಾಕಾರಂ ಭುಜಗಶಯనం ಪದ್ಮನಾಭಂ ಸುರೇಶಂ ವಿಶ್ವಾಧಾರಂ ಗಗನಸದೃಶಂ ಮೇಘವರ್ಣಂ ಶುಭಾಂಗಂ ಲಕ್ಷ್ಮೀಕಾಂತಂ ಕಮಲನಯನಂ ಯೋಗಹೃದ್ಯಾನಗಮ್ಯಂ ವಂದೇ ವಿಷ್ಣುಂ ಭವಭಯಹರಂ ಸರ್ವಲೋಕೈಕನಾಥಂ. ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ನಮಃ. ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪಾದಾರವಿಂದಕ್ಕೆ ಗೋವಿಂದಾನ್ಯ ಗೋವಿಂದ ಇಷ್ಟಾರ್ಪಣ ಅಂತ ಪ್ರಾರ್ಥನೆ ಅದಿನ ದೇವರಿಗೆ ಮಾಡಿ ಕುಂತ್ರಾಡಿ ಸುತ್ತ. ನಮೋಸ್ವರಂತಾಯ ಸಹಸ್ರಮೂರ್ತಿಯೇ ಸಹಸ್ರೋ ಬ್ರಹ್ಮಣ್ಯ ದೇವಾಯ ಗೋಬ್ರಾಹ್ಮಣಾಯ ಕಾಕವಿದಾಯ ಗೋವಿಂದಾಯ ನಮೋ ನಮಃ. ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ದೇವರ ಪ್ರಾರ್ಥನಾ. पूजां समर्पयामि. प्रसन्नार्किं करिष्ये. कावेरी विरजातोऽयं कपिला वारिमिश्रितं मया ಅಂತ प्रेतवाणि शरणं प्रपद्ये सुसंभारे शुभयन्नोऽस्तु. सत्यनारायण स्वरूपेभ्यो ब्राह्मणेभ्यो नमः. ಕೈ ಮುಗಿಲು.